नमस्काराः। इदं संसद टीवी प्रस्तोता डॉक्टर प्रसून कुमार मिश्रः। पश्यन्तां सर्वेषां भवताम् अद्य श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये उपस्थिताः छात्राणां शिक्षकानां च संस्कृतस्य पुनरुत्थानाय मनसि यद् विचाराः सन्ति तत् अहम् अत्र भवता समीपे दर्शयामि। अस्तु, अत्रपि छात्राः सन्ति। आगम्यतां, पश्यताम्। नमो नमः महोदय। संस्कृतस्य रक्षणाय बद्धपरिकरा वयं। भवान् किं चिन्तयति? सत्यं, संस्कृताय सर्वदा वयं कटिबद्धाः स्मः। कारणं संस्कृतयोद्धारः, संस्कृतछात्राः, संस्कृतशिक्षकाः भवन्ति। ते समाजं प्रति गच्छन्ति, अवश्यं समाजे संस्कृतम् आनीतं भवति। सर्वेषां मुखे संस्कृतं गच्छति। कारणं छात्रमुखेन, शिक्षकमुखेन च संस्कृतस्य विकासः, संस्कृतस्य संवर्धनं, संस्कृतस्य योद्धारः यथा युद्धे सैनिकः रक्षां करोति शत्रुभ्यः समाजस्य, तद्वदेव विषयाणां समाजस्य संस्कृतस्य भाषायाः वा संरक्षणं छात्राः शिक्षकाः वा कुर्वन्ति। अतः अस्माभिः अपि तद्वद्रूपेण एव बद्धकटिभिः संस्कृतसेवायै भाव्यम् इति अस्माकीनः कश्चन विश्वासः। तेनैव समाजे तादृशः कश्चन भावः निर्मातुं शक्यते। समाजे तथा जनाः संस्कृत येषां हृदि सर्वदा विलसेत्, संस्कृतमुखेनैव ते स्वकीयं विषयम् उपस्थापयेयुः, आत्मनः प्रकाशं कुर्युः, तादृशः भावः अस्माभिः आनेतुं शक्यते। अतः संस्कृताय बद्धादराः, कटिबद्धाः वयं संस्कृतसैनिकाः, संस्कृतछात्राः, शिक्षकाः वा वयं मिलित्वा तथा समाजे संस्कृताय किञ्चित् प्रयत्नं कुर्मः इति अस्माकं भावः। बहु उत्तमं वदति भवान्। यत् अहं चिन्तयामि, 5 वर्षाणि पूर्वं शेरते यत्र राजबलानां तत् शिविरं, शिविरे भवान् एकवारं मया मिलितवान्। अवश्यम् आम्। संवादशालायां तत्र भवतः कार्यं किम् आसीत्? यदा अहं संवादशालायाम् आसं तदा छात्राणां भाषाव्युत्पत्तिः कथं भवेत्, किञ्चित् भाषायां तेषां प्रावीण्यं, सम्भाषणम् आगतं, तदनु प्रावीण्यं भाषायाः तत्र अस्माभिः 4 सोपानानि निश्चित्य भाषायाः दृढीकरणाय कश्चन प्रयत्नः समारब्धः आसीत्। तत्र ते 4 विषयाः मुख्यरूपेण आसन्। सर्वादौ धाराप्रवाहिता, मुखात् भाषा धाराप्रवाहरूपेण निर्गच्छेत्। द्वितीयं सोपानम् आसीत् धाराप्रवाहानन्तरं शुद्धता, ते शुद्धं वदेयुः। एकोपि दोषाः यथा बालानां न स्यात् तदर्थं ते प्रयत्नं कुर्युः, शुद्धता भवेत्। तदनु शब्दसम्पत्तिः, तेषां शब्दसम्पत्तिः तथा विपुला भवेत्, शब्दान् नूतनतया ते प्रयोक्तुं सामर्थ्यं धरेयुः, तथा प्रयत्नः आसीत्। और अन्ते आसीत् शैली सम्पादनं, तेषां शैली उत्कृष्टा भवेत्। यथा कालिदासः, भासः, व्यासः, ज्येष्ठाः कवयः यथा कुर्वन्ति तद्वत् तेषां भाषा भवेत्। तद् आधारीकृत्य वयं संवादशालायां तेषु दिनेषु भवद्भिः साकं मिलिताः स्मः। भवतः परिचयः? मम नाम परमेशः। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये शिक्षा विभागे व्याकरणशिक्षणपदे अध्यापयन् अस्मि। व्याकरणशिक्षणम् अध्यापयामि शिक्षा विभागे। भवत्याः नाम किम्? मम नाम पादुका। पादुका अर्थः वदतु। श्रीरामचन्द्रस्य पादुका यत् भरतः स्थापित्वा पूजाम् अकुर्वन्, तथा शिवमन्दिरे तथा विष्णुमन्दिरे अपि पादुका प्रदत्तम् आसीत्।
पादुकाः इत्यस्य अर्थः पवित्रं तथा सर्वे अपि यत् पवित्रं करोति तत् पादुका। अस्तु अस्तु बहु उत्तमः बहु उत्तमः। एकवारं विभीषणः अपि उक्तवान् यस्य पादुकां स्वीकृत्य भरत शासनं करोति तद चरणमेव पादमेव द्रष्टुं निहारितुं निहारने के लिए मैं जा रहा अहं तत्र गच्छामि इति तद् पादुकायाः महात्म्य भवती किं वदति? पादुका एतत् अर्थं तो बहवः अनेकानि शब्दानि सन्ति, परन्तु पादुका इति अमृतं, संस्कारिता तथा सरला सुबोधा इति अमृतं पदेन उक्त्वा अस्ति। भवती संस्कृतस्य प्रचार प्रसार कर्तुं किं चिन्तयति? संस्कृतभाषा देवभाषा आसीत्, एतत् प्रचलनम् अवश्यं भवेयुः। संस्कृतभाषा शुद्धा पवित्रा भाषा अस्ति। मानव स्वजीवने यत् संस्कृतभाषा आचरयति तदा जीवने सन्तोष तथा मानविकता एतत् आगच्छति। संस्कृतेन अनेकाः देवान् कृते अपि संस्कृतः श्लोकः अस्ति, ते वक्तुम् अहम् इच्छामि। एकं श्लोकं तु वदतु एव। आम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुता स्तन्वन्ति देवैस्तवे ऋग्वेदे साङ्गपदक्रमोपनिषदे गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदो सुरासुरगणा देवाय तस्मै नमः देवाय तस्मै नमः। अद्भुतम् अद्भुतम्। अस्तु नमो नमः। नमो नमः। भवतः नाम किम्? मम नाम आशुतोषः। आशुतोषः कः अस्ति? आशुः शीघ्रं तोषः प्रसन्नः यस्य सः आशुतोषः। आशुतोषः शङ्करस्य नाम्नः अपि। अद्भुत अर्थं भवान् उक्तवान्, बहु उत्तमम्। शिवस्य महात्म्यं सम्बन्धी आशुतोषस्य महात्म्य सम्बन्धी यत् किमपि मनसि अस्ति चेत् एकवारं वक्तव्यं, न चेत् श्लोकः अपि चलति। श्लोकः मम पार्श्वे अस्ति, नाम अर्थः प्रयुक्तं। शिवस्य विषये आं शिवस्य विषये पङ्क्तिद्वयं। आशुः इत्यस्य आशुः धातुः अस्ति। आशुः शीघ्रं शीघ्रं प्रसन्नः, तत् शीघ्रं प्रसन्नः जातः तत् शिवः अर्थः, शिवस्य अर्थः धातुमाध्यमेन। इदानीं भवान् एकं श्लोकं वदतु। भगवती या शिवस्य किञ्चित् वो कोऽपि। जय भगवती देवी नमो वरदे जय पाप विनाशिनी बहुफल दे जय शुंभे निशुंभ विनाश कृते प्रणमामि तु देवी नारार्ति हरे प्रणमामि तु देवी नारार्ति हरे। भवतः मनसि संस्कृतस्य प्रचार प्रसार सम्बन्धी यद् किमपि अस्ति संक्षेपरूपेण वक्तव्यं। संस्कृतस्य यदि संस्कृत वयं वदामः, संस्कृतस्य मूललाभः कः? संस्कृतस्य मूललाभः संस्कृते ये जनाः वदन्ति या जानन्ति तद् संस्कृतस्य उच्चारणं ये जनाः कुर्वन्ति तत् मुखस्य अभ्यासः भवति, वाणी शुद्धा भवति, मानसिक डिस्प्रेशन् फ्रस्ट्रेशन् इत्यादि भवति न, तत् किमपि पार्श्वे न आगच्छति ये जनाः संस्कृतवाचनं या उच्चारणं करोति या कुर्वन्ति। बहु उत्तमं बहु उत्तमम्। अस्तु महोदय, भवतः परिचयः? मम नाम रविः शुक्लः।
अहं मध्यप्रदेशस्य छतरपुर जनपदान्तर्गतः अस्मि। रवि शब्दस्य अर्थः रविः शब्दस्य अर्थः अस्ति रविः अर्थात् यः संसारस्य प्रकाशं ददाति सा रविः, अर्थात जो संसार को प्रकाश प्रदान करे वही रवि है। रवि शब्दः अस्ति तादृशः तस्य प्रति अथवा तं समर्पित एकं श्लोकं वदतु। ओम हरिः ओम ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृत्यञ्च हिरण्मयेन सवितारथेन देवो जाति भुवनानि पश्यन्। संस्कृतस्य प्रचार प्रसार एतस्य कृते भवतः मनसि का योजना अस्ति? मम मनसि योजना अस्ति अहं यदा समर्थः भविष्यामि तर्हि जनानाम् एकत्रितं कृत्वा किञ्चित् संस्कृत भाषया प्रेरयामि। तर्हि संस्कृतभाषा यदि सम्यक् रूपेण अस्मिन् देशे भविष्यति तर्हि अनेकानि मानसिकपीडामपि ग्रस्ता जनाः अस्ति। तर्हि संस्कृतभाषया रूपेण संस्कृतभाषया प्रभावेन तस्य जनाः मुक्तमपि भविष्यति। तस्य अहं संस्कृतप्रचारप्रसाराय कार्यं करोमि। भवान् पूर्वं किं पठितवान्? अहं शास्त्री आचार्यं च काशी हिंदू विश्वविद्यालय वाराणसी तः कृतवान्। बहु उत्तमं, बहु उत्तमं, धन्यवादः। नमो नमः, नमस्कारः। भवान् कुतः? अहं मूलतः उत्तराखण्डराज्यस्य अल्मोड़ा जनपदतः अस्मि। भवतः नाम किम्? मम नाम दीपांशुः। दीपांशु शब्दस्य अर्थः कः? दीपस्य अंशुः इति दीपांशुः संस्कृतस्य व्युत्पत्तिः वर्तते। दीपस्य किरणानि अर्चिः ये भविष्यन्ति ते एव दीपांशुः इति। भारतवर्षे राज्यस्य नाम वदतु यस्य राज्यस्य प्रथमभाषा संस्कृतः। संस्कृत अनेन वाक्येन मम मनसि बहु आह्लादं, मम बहु प्रसन्नता भवति। अस्माकम् उत्तराखण्डराज्यस्य प्रथमभाषा राज्यभाषा संस्कृतरूपेण भारतीयजनतापार्टी अस्माकं माननीयप्रधानमन्त्री नरेन्द्रमोदी महोदयेन अस्माकम् उत्तराखण्डस्य सर्वप्रथमराज्यभाषा संस्कृतरूपेण कृता। तथा च हिमाचलप्रदेशस्य अपि प्रथमभाषा राज्यभाषा संस्कृत एव वर्तते। अत्र आगमनात् पूर्वं भवान् किं पठितवान्? सर्वप्रथमम् अहं मम सम्पूर्णशिक्षा गुर्जरप्रान्तस्य वलसाडमण्डलात् अभवत्। तत्र अहं श्रीमुक्तानन्द संस्कृतमहाविद्यालय शान्तिमन्त्रितनामाख्य एकं गुरुकुलं वर्तते। तत्र अहं मम सम्पूर्णशिक्षा प्रारम्भप्रवेशिकातः आचार्यपर्यन्तं तत्र मया पठितं। तत्रैव मम सम्पूर्णशिक्षा दीक्षा सर्वं जाता। संस्कृतस्य प्रचार प्रसार कृते भवतः मनसि का योजना अस्ति? सर्वप्रथमम् अहं किञ्चित् शिक्षायाः विषये किञ्चित् वक्तुम् इच्छामि। अस्माकं शिक्षायाः तत्त्वानि भवन्ति। तेषु तत्त्वेषु सर्वप्रथमं शिक्षकः छात्राः च भवन्ति, पाठ्यक्रमः उद्देश्यः पाठ्याचर्या च भवन्ति। यदि वयं सर्वप्रथमं यदि अस्माकं शिक्षकाः अस्माकं छात्राः संस्कृतस्य प्रतिफलं स्वजीवने प्रतिफलदिनचर्या आदिनपर्यन्तं यदि संस्कृतेन एव व्यवहारं कुर्वन्ति चेत्, वयं संस्कृतानुरागिणः यदि संस्कृतेन एव वार्तालापं कुर्मश्चेत् तदैव अस्माकं संस्कृतस्य उत्थानं भविष्यति। यदि वयम् एव संस्कृतं न पठामः, यदि वयं संस्कृतं न वदामः चेत् अस्माकं भाषायाः ह्रासः एव जायते। अतः सर्वप्रथमम् अस्माकं परमकर्तव्यं वर्तते वयं संस्कृतं वदामः, जनान् संस्कृतं प्रति प्रेरयामः इति मम सम्यक् एकं विचारं वर्तते।
सर्वेषां जनानां कृते यदि अस्माकं शिक्षायां सर्वप्रथमं प्रवेशिका ये प्रथमा पूर्वा शिक्षा भवति तदनन्तरम् उच्चशिक्षा भवति छात्रेषु निम्नकक्षायां यदि वयं प्रौद्योगिकमाध्यमेन अद्यत्वे प्रौद्योगिक्याः बहु महत्त्वं वर्तते अनेनैव यदि वयं प्रौद्योगिक्याः उपयोगं कृत्वा यदि संस्कृतविषयान् सम्यक्तया पाठयामश्चेत् तथैव अस्माकं संस्कृतभाषायाः मध्यमकक्षायां पूर्वकक्षायां तस्य उत्थानं भविष्यति यदि वयम् उच्चतरकक्षायां विषये यदि वदामः चेत् तदा अस्माकं ये शोधकर्तारः सन्ति ये PhD इत्यादि विद्यावारिधि इत्यादि विषये ये पठितवन्तः सन्ति ते यदि अस्माकं पूर्वग्रन्थान् सम्यक्तया पठन्ति ये नूतनविषयाः तेषु विषयेषु संस्कृते यदि तेषां पुनः संस्कृते एव लेखनं करिष्यन्ति चेत् अस्माकं संस्कृतस्य उत्थानमेव भविष्यति इति मम विषयः। बहु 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 धन्यवादः। बहु उत्तमः। नमो नमः महोदय। नमो नमः। भवतः नाम? मम नाम राहुलः अस्ति। भवान् कुतः? अहम् उत्तरप्रदेशस्य बदायूं इति उत्तरप्रदेशे बदायूं नाम्ना इति जनपदः अस्ति तत्रत्य अहमस्मि। अत्र कदारभ्य भवान् अत्र अस्ति? अस्य वर्षस्य एव जुलै मासे 7 दिनाङ्के अहम् अत्र आगतः आसम्। तदा एव मम प्रवेशः अत्र जातः आसीत्। तदातः अहम् अत्रैव पठामि। एतस्य पूर्वं भवान् किं पठितवान्? अस्मात् पूर्वं मम शिक्षा महाराष्ट्रे मेरठ इति कथ्यते। तत्र गुरुकुलप्रभाताश्रमः अस्ति। तत्र अहं 6 कक्षातः शास्त्री अन्तिमवर्षपर्यन्तं तत्रैव अध्ययनं कृतवान्। तस्मात् आगत्य अहम् अत्र शिक्षाशास्त्रीं करोमि अस्मिन् समये। संस्कृतस्य प्रचार प्रसार करते भवतः योजना का अस्ति? संस्कृतस्य प्रचारप्रसाराय मम मनसि योजना अस्ति यत् लघवः ये बालकाः सन्ति प्राथमिकविद्यालयेषु ये बालकाः भवन्ति सर्वेभ्यः पूर्वं तेषां मनसि संस्कृतस्य प्रति रुचिः भवेत्। सा रुचिः कथं भविष्यति यथा तेषां मध्ये गत्वा नाटकं यदा भवति संस्कृते एव नाटकस्य प्रसारणं भवेत्। तत्र ते पश्येयुः यत् संस्कृते नाटकं कथं भवति। एकः नूतनः विचारः आगतः। संस्कृतस्य नाटकस्य मञ्चीकरणं भवेत्, मञ्चनं भवेत् इति। अग्रिमयोजना भवतः कः? अग्रिमयोजना मम अस्ति तेषां मध्ये एव गत्वा काव्यपाठः अपि भवेत्। यथा काव्यं हिन्दीभाषायां भवति तत् संस्कृतभाषायां तेषां मध्ये भवेत्। ते अवगच्छन्ति न अवगच्छन्ति अस्य समस्या नास्ति, परं यदा निरन्तरं तेषां मध्ये काव्यपाठः भविष्यति ते ज्ञास्यन्ति तदा तेषां बुद्धौ अपि आगमिष्यति, ते अवगमिष्यन्ति अपि, तदनन्तरं ते संस्कृतस्य प्रति रुचिमपि उत्पादयिष्यन्ति इति। तर्हि एकं श्लोकं वदतु। एके सत्पुरुषा परार्थघटका स्वार्थं परित्यज्य ये सामान्यस्तु परार्थमुद्यमभृता स्वार्था विरोधेन ये ते मीमानुसराक्षसा परहितं स्वार्थाय निघ्नन्ति ये निघ्नन्ति निरर्थकं परहितं ते के न जानीमहे। अस्तु महोदय, बहु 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 उत्तमः। बहु बहु धन्यवादः। स्वागतं भवतां। भवतः नाम किं? मम नाम जगमोहन जुयालः। अहम् उत्तराखण्डतः चमोलीजनपदस्य सेरागाड् ग्रामतः अस्मि। अस्तु, तर्हि मूलविषयः संस्कृतस्य प्रचार प्रसार कर्तुं भवतः योजना का अस्ति? मम योजना इति वर्तते यदि सर्वे जनाः संस्कृतमेव वदन्ति, बालकाः छात्राः अध्यापकाः संस्कृतमयी वातावरणं भवति तर्हि संस्कृतं सर्वे जनानां मुखे आगच्छन्ति। भवतः गृहे के सन्ति? मम गृहे माता अस्ति, पिता अस्ति, मातामही अपि अस्ति। मातामही प्रति एकः श्लोकः बहु प्रचलितः अस्ति अस्माकं शास्त्रे। अभिवादनशीलस्य वृद्धो नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुः नित्यं यशोबलम्।
सर्वे जानन्ति बहु उत्तमं बहु उत्तमम् अन्य भवान् स्वकीयम् एकं श्लोकं वदतु देवी सुरेश्वरी भगवती गंगे त्रिभुवन तारिणी तरल तरंगे शंकर मौली विहारिणी विमले मम मतिरास्तां तव पद कमले। बहु उत्तमं बहु उत्तमं धन्यवादः। बहुत धन्यवादः। वयं दृष्टवन्तः छात्राणां विचाराः कथम् अस्ति ते इतः गत्वा किं करिष्यति कथं करिष्यति संस्कृतस्य प्रचार प्रसारार्थं बहु कार्यं करिष्यति। तो अस्मिन् कार्यक्रमे एतावदेव। नमस्काराः। संसद टीवी के और भी प्रोग्राम्स देखने के लिए सब्सक्राइब करें हमारा YouTube चैनल और हाँ, इन्हें लाइक और शेयर करना ना भूलें।